श्री गणेशाय नमः। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नरमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नरमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नरमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नरमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नरमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने नम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम
ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं रूं ह्रीं रौं ह्राः हेरम्बायै नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः
पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम्
अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं ह्रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं ह्रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं ह्रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं ह्रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं रूं ह्रें रौं राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति।